बुधो बुद्धिमतां श्रेष्ठो बुद्धिदाता धनप्रदः। प्रियङ्गुकुलिकाश्यामः कञ्जनेत्रो मनोहरः। ग्रहोपमो रोहिणेयः नक्षत्रेशो दयाकरः। विरुद्धकार्यहन्ता सौम्यो बुद्धिविवर्धनः। चन्द्रात्मजो विष्णुरूपी ज्ञानी योग्यानिनायकः। ग्रहपीडाहरो दार पुत्रधान्यपशुप्रदः। लोकप्रियः सौम्यमूर्तिः गुणिदो गुणिवत्सलः। 25 नामानि बुधस्यैतानि यः पठेत्। स्मृत्वा बुधं सदा तस्य पीडा सर्वा विनश्यति। तद्दिने वा पठेद्यस्तु लभति स मनोगतम्। बुधो बुद्धिमतां श्रेष्ठो बुद्धिदाता धनप्रदः। प्रियङ्गुकुलिकाश्यामः कञ्जनेत्रो मनोहरः। ग्रहोपमो रोहिणेयः नक्षत्रेशो दयाकरः। विरुद्धकार्यहन्ता सौम्यो बुद्धिविवर्धनः। चन्द्रात्मजो विष्णुरूपी ज्ञानी योग्यानिनायकः। ग्रहपीडाहरो दार पुत्रधान्यपशुप्रदः। लोकप्रियः सौम्यमूर्तिः गुणिदो गुणिवत्सलः। 25 नामानि बुधस्यैतानि यः पठेत्। स्मृत्वा बुधं सदा तस्य पीडा सर्वा विनश्यति। तद्दिने वा पठेद्यस्तु लभति स मनोगतम्। बुधो बुद्धिमतां श्रेष्ठो बुद्धिदाता धनप्रदः। प्रियङ्गुकुलिकाश्यामः कञ्जनेत्रो मनोहरः। ग्रहोपमो रोहिणेयः नक्षत्रेशो दयाकरः। विरुद्धकार्यहन्ता सौम्यो बुद्धिविवर्धनः। चन्द्रात्मजो विष्णुरूपी ज्ञानी योग्यानिनायकः। ग्रहपीडाहरो दार पुत्रधान्यपशुप्रदः। लोकप्रियः सौम्यमूर्तिः गुणिदो गुणिवत्सलः। 25 नामानि बुधस्यैतानि यः पठेत्। स्मृत्वा बुधं सदा तस्य पीडा सर्वा विनश्यति। तद्दिने वा पठेद्यस्तु लभति स मनोगतम्।